दशकं 4 श्लोक 4, 5, 6 अस्फुटे वपुषिते प्रयत्नतो धारये मधिषणां मुहुर्मुहुः तेन भक्तिरस मन्तरार्द्रता मुद्वहेम भवदङ्घ्रि चिन्तकाः अस्फुटे वपुषिते प्रयत्नतो धारये मधिषणां मुहुर्मुहुः तेन भक्तिरसमन्तरार्द्रता मुद्वहेम भवदङ्घ्रिचिन्तकाः विस्फुटावयव भेद सुन्दरं त्वद्वपुस्सुचिर शीलनावशात् आश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वदाश्रयाः विस्फुटायव भेदसुन्दरं त्वद्वपुस्सुचिरशीलनावशात् आश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वदाश्रयाः ध्यायतां सकलमूर्तिमीदृशी मुन्मिषन्मधुरता हृतात्मनां सान्द्रमोदरसरूपमान्तरं ब्रह्मरूपमयि तेव भासते ध्यायतां सकलमूर्तिमीदृशी मुन्मिषन्मधुरता हृतात्मनां सान्द्रमोदरसरूपमान्तरं ब्रह्मरूपमयि तेव भासते अस्फुटे वपुषिते प्रयत्नतो धारये मधिषणां मुहुर्मुहुः तेन भक्तिरसमन्तरार्द्रता मुद्वहेम भवदङ्घ्रिचिन्तकाः विस्फुटावयवभेदसुन्दरं त्वद्वपुस्सुचिरशीलनावशात् आश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वदाश्रयाः ध्यायतां सकलमूर्तिमीदृशी मुन्मिषन्मधुरता हृतात्मनां सान्द्रमोदरसरूपमान्तरं ब्रह्मरूपमयि तेव भासते।